ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु ठञधिकारे आर्हीयप्रकरणस्य पञ्चमं पाठं गतपाठम् अस्माकं क्रमे पठितवन्तः। तद्धितेषु आर्हीयप्रकरणे वयं भवामः। आम्, तस्मिन् पञ्चमे पाठे सर्वादौ वयं तदेव अध्यर्थपूर्वद्विगोर्लुगसंज्ञायाम् इति सूत्रस्थं विचारं कृतवन्तः। तत्र तस्य सूत्रार्थस्तु दृष्ट एव। अध्यर्थपूर्वात् द्विगोश्च परस्य आर्हीयस्य लुक् स्यात् इति। तत्र अध्यर्थकंसम् इति रूपं साधितं। तत्र आर्हीयस्य प्रत्ययस्य टिठनः लुक् दृष्टः। एवमेव द्विकंसम् अध्यर्थकंसेन क्रीतम् अध्यर्थकंसं द्विकंसेन क्रीतं द्विकंसम् इति उदाहरणं तत्र अस्माभिः दृष्टम्। एवं खलु। ततश्च तत्र द्विकंसेन क्रीतम् इति न, द्वाभ्यां कंसाभ्यां क्रीतम् इति विग्रहः तत्र युज्येत। अस्तु। ततश्च तत्र संज्ञायां तु पाञ्चकपालिकम् इत्येव उदाहरणं भवति इति अपि तत्र दृष्टम्। संज्ञायां गम्यमानायां तु तदस्य परिमाणम् इत्यनेन सूत्रेण ठञ् प्रत्ययः एव भवति, तस्य लुक् न भवति। तत् पाञ्चकपालिकम् इति उदाहरणं तत्र भवति। ततः विभाषाकार्षापणसहस्राभ्याम् इति सूत्रं पठितम्। नाम तत्र कार्षापण इत्यस्मात् शब्दात् सहस्र इति शब्दात् च विभाषा लुक् भवति। एवं खलु। नाम आर्ह्यार्थे विहितस्य तद्धितप्रत्ययस्य विकल्पेन लुक् भवति इति। अतः तत्र अध्यर्थकार्षापणिकम् इति उदाहरणद्वयम् इदं पठितं। द्विकार्षापणं द्विकार्षापणिकम् इति च उदाहरणद्वयं पठितं। पुनः अत्र टिठन् प्रत्ययः भवति, तस्य लुक् भवति इति मूले एव उक्तं। यत्र कार्षापण इत्यस्य शब्दस्य स्थाने वार्तिकेन प्रतीति आदेशः भवति। कार्षापणात् टिठन् वक्तव्यः प्रकृतेः प्रतिरादेशश्च वा इति खलु उच्यते। अतः तत्र द्विप्रतीकम् इति उदाहरणद्वयम् इतोपि साधितम्। अपि च अध्यर्थसहस्रम् अध्यर्थसाहस्रं द्विसहस्रं द्विसाहस्रम् इति सहस्रपक्षीयाणि अपि उदाहरणानि अस्माभिः विकल्पेन 4 उदाहरणानि तस्यापि दृष्टानि। समीचीनम्। एतावान् विचारः अस्माभिः तत्र कृतः। अपि च पुरा तत्र या शङ्का अस्माकं जाता आसीत्, नाम द्विशूर्प इत्यत्र ठञ् कथं वा भवितुमर्हति, द्विशौर्पिकम् इति रूपं कथं वा भवितुमर्हति, तस्यापि अस्माभिः विशेषेण तस्याः समस्यायाः अथवा तस्याः शङ्कायाः अपि परिहारः अत्र प्राप्तः। तत्र च व्याख्यात्रा इत्थमुक्तमासीत्। न च द्वाभ्यां शूर्पाभ्यां क्रीतं द्विशूर्पं तेन क्रीतं द्विशौर्पिकम् इति पूर्वोक्तोदाहरणे ठञो लुक् स्यादिति वाच्यं द्विगुनिमित्तस्य आर्हीयस्य लुगिति व्याख्यानातित्यलम् इति तत्र अस्माभिः पठितम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः च इत्थम् आसीत्। लुगभावे तु संख्यायाः संवत्सरसङ्ख्यस्य च संख्यायाः संवत्सरसङ्ख्यस्य च इत्युत्तरपदवृद्धिः। एवं खलु। इति तत्र एषा पङ्क्तिः अस्माभिः
नैव, एषा अन्तिमा पङ्क्तिः नासीत्। अस्माभिः अग्रिमस्य सूत्रस्यापि आरम्भः कृतः आसीत्, सत्यं। द्वित्रिपूर्वान् निष्कात् इति अस्य सूत्रस्य पदपरिचयादिकम् अपि च अर्थोऽपि विहितः। द्वित्रिपूर्वान् निष्कात् लुग्वा स्यात् इति तेन उच्यते। नाम आर्हीयस्य प्रत्ययस्य तादृश शब्दात्, तादृशनिष्कशब्दात् विहितस्य यः निष्कशब्दः द्विपूर्वः अथवा त्रिपूर्वः भवति, तस्मात् आर्हीयस्य प्रत्ययस्य लुक् भवति, विकल्पेन भवति इति तस्य अर्थः केवलः अस्माभिः तत्र दृष्टः। एवं खलु। अधुना तावत् वयम् अत्र अस्य अग्रे उदाहरणं द्रक्ष्यामः। समीचीनं। तत्र उदाह्रियते। आम्, तदेव व्याख्यायाः गतपाठस्य अन्ते लुग् वा स्यादिति आर्हीयस्य इति शेषः, नाम तदेव द्वित्रिपूर्वान् निष्कात् इत्यस्य अर्थसम्बन्धिनी एव पङ्क्तिः गतपाठस्य अन्ते व्याख्यायाः आसीत्। सम्यक्। अयम् आसीत् पञ्चमः पाठः आर्हीयस्य प्रकरणस्य। अधुना तावत् तद्धितेषु ठञधिकारे आर्हीयप्रकरणस्यास्य अयं षष्ठः पाठः तत्र आरब्धो भवति। समीचीनम्। आम्, तर्हि एतेनापि विकल्पेन लुक् क्रियते। अतः लुकः पक्षीयम् उदाहरणं प्रस्तौति द्विनिष्कम् इति। तत्र व्याख्याता कथयति द्विनिष्कमिति ठञो लुक् समासात् ठको सम्भवात् इति। नाम समासात् ठक् प्रत्ययस्य सम्भवः न भवति, ठक् प्रत्ययः भवितुं नार्हति। समासात् ठकः असम, नाम ठक् प्रत्ययः, सत्यं ठक् प्रत्ययः न भवति, अतः ठञ् एव भवति। अत्र ठञः लुक् च भवति। आम्, प्रकृते प्राग्वतेष्ठञ् इत्यनेन औत्सर्गिकः यः ठञ् भवति, सः ठञ् अत्र एतत् सूत्रेण सह सम्बन्धम् अवाप्य द्वित्रिपूर्वान् निष्कात् इत्यनेन सूत्रेण अत्र विहितः भवति ठञ्। अतः प्रकृते तदेव असमासे निष्कादिभ्यः इत्युक्तं खलु। अतः प्रकृते समासः अस्ति इति कृत्वा ठक् न सम्भवति, ठञ् एव सम्भवति। परन्तु परमनैष्किकः इत्यादीनि अपि उदाहरणानि पूर्वं साधितानि खलु। तत् समासान्तात् ठकि सति अपि साधितान्येव खलु। वा न वा? तर्हि द्विनिष्क इति शब्दपक्षेपि का आपत्तिः ठकः विधाने इति मम चिन्तनं। भवतु, व्याख्यातुः अनुसारं ठञ्यमेव अत्र पश्यामः। एवं तर्हि द्विनिष्कठञ्, द्विनिष्कठञ् इत्यवस्थायां तदेव अत्र विग्रहः कथं द्विनिष्केण क्रीतम् इति विग्रहः कर्तव्यः। तृतीयान्तात् ठञ् प्रत्ययः भवति, तस्य ठञः विकल्पेन लुकृकेन द्वित्रिपूर्वान् निष्कात् इत्यनेन। समीचीनम्। ततः अग्रे द्विनिष्कम् इति रूपं तु सिद्धं, द्विनैष्किकम् इत्यपि रूपं प्रदत्तं वर्तते। द्विनैष्किकम् इति पक्षे तत्र परिमाणान्तस्या संज्ञाषाणयोः इत्यनेन सूत्रेण निष्क् इत्यत्र नकारोत्तरवर्ती यः इकारः अस्ति तस्य इकारस्य वृद्धिः भवति। अतः द्विनैष्किकम् इति च रूपं तत्र सिद्धं भवति। समीचीनम्। एवमेव त्रिपूर्वादपि तथैव त्रिनिष्केण क्रीतं त्रिनिष्कं तावदेव। तदेव द्वित्रिपूर्वान् निष्कात् इत्यनेन सूत्रेण प्रकृते प्राग्वतेष्ठञ् इत्यनेन यः अधिकृतः ठञ् सः ठञ् विधीयते। अतः त्रिनिष्कठञ् अस्य ठञः च लुक् भवति। केन? एतेनैव
अस्माकं द्वित्रिपूर्वान् निष्कात् लुक् उक्तः त्रिनिष्कम् इति रूपं भवति। पक्षे तु नाम यस्मिन् पक्षे लुक् न भवति तस्मिन् पक्षे तु त्रिनैष्किकं तदेव परिमाणान्तस्या संज्ञाषाणयोः इत्यनेन सूत्रेण उत्तरपदादिवृद्धिः तेन भवति। त्रिनैष्किकम् इति रूपं तत्र सिद्धं भवति। एवं खलु? इति एतावान् विशेषः अस्य सूत्रस्य उदाहरणेषु भवति। अत्र एकं वार्तिकम् उच्यते। तच्च वार्तिकं वर्तते एवम्। बहुपूर्वात् चेति वक्तव्यम्। एवं खलु? तत्र बहु इति शब्दः पूर्वं वर्तते यस्मात्, तत् बहुपूर्वं, तस्मात्, बहुपूर्वात् च इति अव्ययं भवति, इति चापि अव्ययं भवति। वक्तव्यं नाम वाच्यं। समीचीनम्। अतः तत्र नाम विकल्पेन लुकः उपसंख्यानं कर्तव्यम् अथवा विकल्पेन लुकः वचनं वक्तव्यम् इति भावः। अतः बहुनिष्कं बहुनैष्किकम् एवं खलु? बहुनिष्केण क्रीतम् इति विग्रहः। तत्र टा प्रत्ययः नाम तृतीयान्तात् टा इत्यन्तात् बहुपूर्वात् यदि वक्तव्यम् इत्यनेन सूत्रेण तत्र यः ठञ् प्रत्ययः भवति तस्य प्रकृते च ठञ् प्रत्ययः यः वर्तते सः औत्सर्गिकः ठञ् वक्तव्यः। एवं खलु? यतः द्वित्रिपूर्वान् निष्कात् इत्यत्र तु द्वि अपि च त्रि नैव। तत्र अस्माभिः ठञ् केन विहितः? द्वित्रिपूर्वान् निष्कात् इति गत उदाहरणे तेन ठञ् तु प्राग्वतेष्ठञ् इत्यनेन एव। यदि मया गत उदाहरणे द्वित्रिपूर्वान् निष्कात् इत्यनेन ठञ् उक्तः स्यात् तर्हि तत् परिष्करणीयं। प्राग्वतेष्ठञ् इति औत्सर्गिकेण एव तत्र ठञ् वक्तव्यः। समीचीनम्। अस्तु, तर्हि प्रकृतेपि सः एव ठञ्। अतः तस्य ठञः यस्मिन् पक्षे लुक् भवति बहुनिष्केण क्रीतं तत्र बहुनिष्कम् इत्येव रूपम्। एवं किल? यस्मिन् पक्षे लुक् न भवति तस्मिन् पक्षे तु तदेव परिमाणान्तस्या संज्ञाषाणयोः इत्यनेन सूत्रेण उत्तरपदादिवृद्धौ सत्यां तत्र बहुनैष्किकम् इति रूपं तत्र भवति। ठस्य इकादेशः उत्तरपदादिवृद्धौ सत्यां ककारोत्तरवर्तिनः अकारस्य च लोपे सति द्विनैष्किक इति शब्दः सिद्धः भवति। ततः पूर्वरूपं च विधाय द्विनैष्किकम् इति नैव बहुनैष्किकम् इति रूपं तत्र सिद्धं भवति इति अयं विशेषः अस्मिन् वार्तिके भवति। ततः अत्र अधुना वयम् अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रम् अत्र भवति एवं बिस्ताच्च इति सूत्रे द्वे पदे स्तः। बिस्तात् इति तत्र पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। च इति अव्ययपदं भवति। एवं खलु? तत्र प्रकृतसूत्रं प्रति द्वित्रिपूर्वान् निष्कात् इत्यस्मात् सूत्रात् द्वित्रिपूर्वात् इति विभाषाकार्षावणसहस्राभ्याम् इत्यस्मात् सूत्रात् विभाषा इति अध्यर्धपूर्वदिगोर्लुसंज्ञायाम् इत्यस्मात् सूत्रात् अध्यर्धपूर्वदिगोः इति अपि च लुक् आर्हादगोपुच्छसङ्ख्यापरिमाणार्थक इत्यस्मात् सूत्रात् आर्हात् इति इमानि पदानि। किञ्च तद्धिताः ज्ञापरातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति इमानि च सूत्राणि अत्र अनुवर्तन्ते। सम्यक्। ततः
प्रकृते सूत्रार्थः कर्तव्यः वर्तते। व्याख्याता कथयति आर्हीयस्य लुगिति आर्हीयस्य लुग्वा इति शेषः। एवं खलु। प्रकृते विभाषा इत्यस्यापि अनुवर्तनम् अस्माभिः स्वीकृतमेव अस्ति, अतः वा इति आगच्छति। लुग्वा इति शेषः। तर्हि तत्र नाम कीदृशः नाम द्वित्रिपूर्वात् बिस्तात् इत्यपि अर्थः अत्र कर्तव्यः। अत एव उदाहरणं तत्र द्विबिस्तं द्विबैस्तिकम् इत्यादि। तत्र द्वाभ्यां बिस्ताभ्यां क्रीतमिति विग्रहः उच्यते। ठञः पाक्षिकः लुक् द्वाभ्यां बिस्ताभ्यां क्रीतम् इत्यस्मिन् अर्थे तत्र तदेव प्रकृते तद्धितार्थोत्तरपदसमाहारे च इत्यनेन सह समासः अपि आश्रयणीयः भवति। अपि च प्राग्वतेष्ठञ् इत्यनेन तत्र औत्सर्गिकः ठञ् प्रत्ययः अपि विधीयते। तस्य ठञः एकस्मिन् पक्षे लुग् भवति। तत्र द्विबिस्त इत्येव अवशिष्यते। सुप्रत्ययः तस्य अम् पूर्वरूपं च विधाय द्विबिस्तम् इति रूपं सिद्धं भवति। पक्षे नाम यत्र ठञ् भवति ठञः पक्षे तत्र परिमाणान्तस्य संज्ञाषाणयोः इत्यनेन उत्तरपदादिवृद्धौ सत्यां द्विबैस्तिकम् इत्यपि रूपं भवति। एवं खलु। इत्यादि इति कथयति। नाम तत्र वार्तिकस्थविषयोऽपि तत्र अन्तर्भवति। बहुपूर्वात् चेति वक्तव्यं तदपि अत्र अन्तर्भवति। तद् कथयति बहुबिस्तं बहुबैस्तिकम् इत्युदाहर्यं नाम आदिशब्दात् वार्तिकस्थः विषयः अपि अत्र अस्माभिः आनेयः भवति। अतः प्रकृते तत्र बहुबिस्तेन क्रीतम् इत्यस्मिन् अर्थे ठञ् सति तत्र अथवा तदेव बहु अथवा बहुभिः बिस्तैः क्रीतम् इत्यस्मिन् अर्थे तत्र ठञ् सति बहुबिस्त इति शब्दात् ठञः लुक् भवति। लुकि च सति बहुबिस्तम् इत्येव तत्र रूपम् अस्माकं दृश्यते। सम्यक्। पक्षे तु यत्र लुक् न भवति तत्र बहुबैस्तिकम् इति रूपं भवति। तत्रापि तदेव उत्तरपदादिवृद्धिः या वर्तते सा अस्माभिः तन्नाम उत्तरपदादिवृद्धिः तदेव परिमाणान्तस्य संज्ञाषाणयोः इत्यनेन एव अत्रापि अवगन्तव्या। बहुबैस्तिक बहुबैस्त इक बहुबैस्त इक बहुबैस्तिक इति रूपं सुप्रत्ययः तस्य अम् आदेशः पूर्वरूपं च विधाय बहुबैस्तिकम् इति रूपं तत्र सिद्धं भवति। समीचीनम्। व्याख्याता अग्रे कथयति बहुपूर्वाच्च इति वार्तिकस्य अत्राप्यनुवृत्तेः भाष्ये उक्तत्वात्। नाम आदिशब्दात् तदपि उदाहरणमत्र ग्राह्यं बहुबैस्तिकम् इत्यादि। कुतः यत् बहुपूर्वाच्च इति यद् वार्तिकं वर्तते तस्य वार्तिकस्य अत्रापि अनुवर्तनं भवति इति भाष्ये तथा उक्तं वर्तते। भाष्ये च लक्ष्यानुरोधात् तथा उच्यते इत्यपि वयं जानीमः। समीचीनं। ततः तत्र अस्मिन् सूत्रे तावत् एतावानेव विशेषः अत्र भवति। अधुना वयम् अत्र अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं भवति इत्थं विंशतिकात् खः इति। एवं खलु सत्यं। विंशतिकात् इति पञ्चम्यन्तं पदं भवति। एकवचनं पञ्चमी विभक्तेः अत्र भवति। ततश्च खः इति विधीयमानं प्रथमान्तं पदम् अत्र भवति। समीचीनं। तत्र
प्रकृतसूत्रं प्रति किं किम् अनुवर्तते तत् द्रष्टव्यं वर्तते। अध्यर्थपूर्वद्विगोर्लुसंज्ञायाम् इत्यस्मात् अध्यर्थपूर्वद्विगोः इत्यनुवर्तते। अतः एव तत्र व्याख्याता सूत्रार्थं प्रति इङ्गितं कुर्वन्नपि कथयन्नस्ति अध्यर्थपूर्वात् द्विगोः इत्येव। एवं खलु कथयति पूर्वसूत्रयोः अध्यर्थपूर्वादिति इत्यस्य असम्भवात् द्विगोः इत्यस्य प्रयोजनाभावात् अननुवृत्तावपि इह तदनुवर्तते इति भावः। अस्तु एतत् पश्चात् द्रक्ष्यामः। आदौ अन्यदपि किं किम् अत्र अनुवर्तते तत् पश्यामः। आर्हादुगोपुच्छसङ्ख्यापरिमाणात् ठक् इति अस्मात् सूत्रात् प्रकृते आर्हात् इति अनुवर्तते। ततः तद्धिताः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् समर्थानां प्रथमाद्वा एते च अधिकाराः अत्र लभ्यन्ते। समीचीनं। ततश्च तत्र सूत्रार्थः अस्माभिः भवति ज्ञातव्यः। तत्र कथयति व्याख्यात्रा नाम तदेव अध्यर्थपूर्वात् द्विगोः इत्येव। तर्हि समग्रतया सूत्रार्थः अत्र कथं ज्ञातव्यः इति चेत् अध्यर्थपूर्वात् विंशतिक इति शब्दात् एवं खलु द्विगु इत्यपि अनुवर्तते। अध्यर्थपूर्वकविंशतिके यः शब्दः द्विगुसमासयुक्तश्च यः विंशतिक इति शब्दः तस्मात् शब्दात् आर्ह्येषु अर्थेषु खप् प्रत्ययः भवति इति तस्य अर्थः। सम्यक्। अधुना लुकः प्रसङ्गः नास्ति, अधुना खप् प्रत्ययविधानप्रसङ्गः वर्तते। लुक् प्रसङ्गः सम्पन्नः सद्यः। तदेव व्याख्याता कथयति पूर्वसूत्रयोः अध्यर्थपूर्वात् इति असम्भवात्। नाम पूर्वसूत्रद्वयं किं विस्ताच्च द्वित्रिपूर्वान् निष्कात् इति च यत् सूत्रद्वयं वर्तते तत्सूत्रद्वये एवं खलु। नाम पूर्व इति असम्भवात् नाम असम्भवः भवति। तत्र अध्यर्थपूर्वलुगु इति न सम्भवत्येव, यतः द्वित्रिपूर्वात् इति उक्तम्। एवं खलु कथयति असम्भवात् द्विगोः इत्यस्य प्रयोजनाभावात्। नाम द्विगोः इत्यस्य तत्र प्रयोजनं नास्ति। सम्यक्। तदनुवृत्तावपि नाम तस्य अनुवृत्तौ सत्याम् अपि तद् अननुवृत्तावपि नाम तत्र पूर्वसूत्रयोः अध्यर्थपूर्वाद् इत्यस्य अपि च द्विगोः इत्यस्य अनुवर्तनं न भवति, इह तदनुवर्तते इति भावः। अत्र तु परन्तु तस्य अनुवर्तनं भवत्येव इति तत्र उच्यते। समीचीनं। ततश्च तत्र आम् अग्रे किं कथयति अध्यर्थविंशतिकीनम् इति उदाहरणं दीयते। अध्यर्थविंशत्या क्रीतम् अध्यर्थविंशतिकम् इति विंशतिरिंशद्भ्याम् इति योगविभागात् कन् एवं खलु विंशतिरिंशद्भ्यां द्वुन्नसंज्ञायाम् इति खलु अस्माभिः सूत्रं पठितं। तत्र योगविभागचर्चा अपि कृता। इष्टानां रूपाणां साधनाय योगविभागाश्रयणमपि तत्र अस्माभिः कृतं खलु। अतः तत्र विंशतिक नाम अध्यर्थविंशतिक इति शब्दः सिद्धः भवति। एवं खलु किमुक्तं पूर्वम् अध्यर्थविंशत्या क्रीतम् अध्यर्थविंशतिकं नाम अध्यर्थविंशतिक इति शब्दः आदौ साधितः। समीचीनं। विंशतिरिंशद् योगविभागात् कन् नाम अत्र कन् भवति योगविभागात् भवति। अग्रे उच्यते अध्यर्थविंशतिकेन क्रीतम् इति विग्रहः। ततः अपि अग्रिमः विग्रहः अत्र अस्माभिः केन क्रियते इति चेत् अध्यर्थविंशतिकेन क्रीतम् इत्युच्यते। समीचीनं। तर्हि विंशतिकेन क्रीतम् इत्यस्मिन् अर्थे तत्र विंशतिकात् खः इत्यनेन सूत्रेण खप् प्रत्ययः भवति। समीचीनम्। अतः अध्यर्थविंशतिक ख
तस्य स्थाने ईनादेशः अध्यर्धविंशतिका ईन अध्यर्धविंशतिका इत्यत्र ककारोत्तरवर्ती यः अकारः वर्तते तस्य अकारस्य यस्य चैतन्येन लोपः अध्यर्धविंशतिक ईन विंशतिकीन समीचीनं सुप्रत्ययः अं पूर्वरूपं च विधाय अध्यर्थविंशतिकीन इति अध्यर्थविंशतिकीनम् इति रूपं तत्र सिद्धं भवति। समीचीनं। ततः तत्र अग्रे उदाहरणान्तरमपि वर्तते। इति तु अध्यर्थपूर्वस्य उदाहरणम् उक्तम्। इदानीं द्विगुपूर्वस्यापि उदाहरणम् उच्यते। तत्र मूले पश्यन्तु, द्विविंशतिकीनम् इति कथयति। द्वाभ्यां विंशतिकाभ्यां क्रीतम् इति विग्रहः अत्र भवति। सम्यक्। अस्मिन् अर्थे इति विग्रहे तदेव प्रकृते विंशतिकात् खः इत्यनेन सूत्रेण द्विविंशतिक इत्यस्मात् शब्दात् तत्र तत्र द्विविंशतिक इत्यस्मात् शब्दात् विंशतिकात् खः इत्यनेन सूत्रेण खप् प्रत्ययः भवति, ईनादेशः भवति, अलोपः भवति। द्विविंशतिक ईन द्विविंशतिकीन सु अं पूर्वरूपं च विधाय द्विविंशतिकीनम् इति रूपं तत्र सिद्धं भवति। समीचीनम्। इति एतावान् विशेषः एतत् सूत्रगतः भवति। अग्रे अत्र सूत्रं पठ्यते। खार्याईकन् इति। सम्यक्। सूत्रस्य पदच्छेदमादौ कुर्मः। तत्र खार्याः इति पञ्चम्यन्तं पदं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। ईकन् ईकन् इति विधीयमानं प्रथमान्तं भवति। प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनम्। आम्, प्रकृतसूत्रं प्रति कथयति व्याख्याता। अध्यर्थपूर्वात् इति द्विगोः इति चानुवर्तते। तदेव अध्यर्थपूर्वद्विगोर्लघुसंज्ञायाम् इत्यस्मात् सूत्रात् अध्यर्थपूर्वद्विगोः इति पदस्य अनुवर्तनं भवति। तदनन्तरम् आर्हात् गोपुच्छसङ्ख्यापरिमाणात् ठक् इत्यस्मात् आर्हात् ततः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एतेषां च अनुवर्तनम् अत्र भवति। एवं खलु। ततः कथयति व्याख्याता इति अभिप्रेत्य उदाहरति। नाम तत् अनुवर्तते इति कृत्वा अत्र उदाहरणं ददाति। परन्तु सूत्रार्थः कथं कर्तव्यः इति चेत् अध्यर्थपूर्वकखारीशब्दः यः वर्तते अथवा द्विगुसमासयुक्तः यः खारीशब्दः वर्तते तादृशान्तात् शब्दात् अथवा तादृशान्तात् प्रातिपदिकात् आर्हीयेषु अर्थेषु ईकन् इति प्रत्ययः भवति। तत्र उदाहृतं खारीकं द्विखारीकं नैव अध्यर्धखारीकं द्विखारीकम् इति। अध्यर्थशब्दस्य च अर्थः अस्माभिः पूर्वं दृष्ट एव। सम्यक्। तर्हि तत्र कथयति अग्रे तदस्य परिमाणम् इति ठञ् तस्य च लुकि प्राप्ते ईकन्। एवं खलु। तत्र तदस्य परिमाणम् इत्यनेन सूत्रेण ठञ् प्रत्ययः भवति। एवं खलु। ठञः लुक् प्राप्तः, परन्तु लुकं प्रबाध्य ठञः वस्तुतः ठञः लुकि प्राप्ते इति कथयति खलु। आम्। तर्हि तु आम्, प्रकृते ठञः लुकि प्राप्ते ईकन् भवति। नाम ठञः लुक् भवति, परन्तु लुगपि अत्र नापेक्षितः। वस्तुतः ठञपि नापेक्षितः इत्येव खलु। साक्षात् ईकन् एव अत्र वक्तव्यः खलु। ईकन् प्रत्ययः विधीयमानः अस्ति इति कृत्वा अतः ठञः लुकि प्राप्ते ईकन्। नाम यदि ठञः लुकः प्राप्तिः यदि प्रदर्श्यते तर्हि तु ठञ् अपि तत्र स्यात्। अस्तु, ठञ् इति यदि स्यात् तर्हि ठञः प्राप्तिः अत्र अथवा ठञं प्रबाध्य प्रकृते ईकन् भवति इति वा वक्तव्यं। सम्यक्। तर्हि अध्यर्थखारी ईक
ईकन् इत्यस्य ईक इति अवशिष्यते। इत्यवस्थायां तत्र अध्यर्थखारी इत्यत्र यः वर्तते ईकारः, तस्य ईकारस्य लोपः भवति। अध्यर्थखार् ईक, अध्यर्थखारीक इति रूपं तत्र सिद्धं भवति। सुप्रत्ययः तस्य स्थाने अं पूर्वरूपं च विधाय अध्यर्थखारीकम् इति रूपं सिद्धं भवति। एवमेव तत्र द्विखार्याः क्रीतं, द्विखार्या क्रीतम् इति विग्रहे द्विखारीकम् इति रूपं सिद्धं भवति। तत्र द्विखारी इत्यस्मात् शब्दात् ईकन् प्रत्ययः भवति। द्विखारी ईक, तत्रापि यस्य चेत्यनेन ईकारलोपः। द्विखार ईक, द्विखारीक, सु अं पूर्वरूपं च विधाय द्विखारीकम् इति रूपं तत्र भवति सिद्धं। सम्यक् इति एतावान् विशेषः अत्र सूत्रे भवति। तत्र वार्तिकम् अग्रे उच्यते। तच्च वार्तिकं भवति एवम्। केवलायाश्चेति वक्तव्यम् इति। नाम तत्र अध्यर्थखारी इति शब्दात् तु उच्यते एव, तत्र अध्यर्थपूर्व इत्यस्य अनुवर्तनं भवत्येव इति। परन्तु केवलाया खारी इति वर्तते, अर्थात् खारी इति शब्दात् केवलात् न तु खार्यन्तात् अपि, खार्यन्तात् तु उक्तमेव, परन्तु खारी इति शब्दादपि तत्र ईकन् इति प्रत्ययः वक्तव्यः। समीचीनं। तर्हि तत्र तदेव खार्या क्रीतम् इत्यस्मिन् उदाहरणे, इत्यस्मिन् विग्रहे तत्र तदेव नाम खारीकम् इति रूपमपि सिद्ध्यति। एवं खलु। तर्हि तत्र खारी इति शब्दात् ईकन् प्रत्ययः, खारी ईकन्, यस्य चेत्यनेन ईकारलोपः, खार् ईक, खारीक, सु अं पूर्वरूपं च विधाय खारीकम् इति रूपं तत्र सिद्धं भवति। समीचीनम्। इति वार्तिकस्य स्वारस्यम्। अग्रे एवम् अग्रिमं सूत्रम् अधुना पठ्यते। तच्च वर्तते एवम्। पणपादमाशशताद्यत् इति। तत्र सूत्रे पणपादमाशशतात् इति एकं पदं भवति। यत् इति च अपरं द्वितीयं पदं भवति। तत्र पणश्च पादश्च माशश्च शतञ्च, पणपादमाशशतं समाहारद्वन्द्वः भवति। तस्मात् पणपादमाशशतात् एवं खलु पञ्चम्यन्तम् इदं पदमित्युक्तमेव। यत् इति प्रथमान्तम् इत्यपि उक्तमेव। प्रकृते अध्यर्थपूर्वदिगोर्वसंज्ञायाम् इत्यस्मात् अध्यर्थपूर्वदिगोः इति अनुवर्तते। आरहादगो पुच्छसङ्ख्यापरिमाणमण्टक इत्यस्मात् सूत्रात् आरहात् इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति च तत्र अनुवर्तते। समीचीनम्। किञ्च तत्र तदेव व्याख्याता कथयन् अस्ति। अध्यर्थपूर्वादिति दिगोः इति च अनुवर्तते इति अभिप्रेत्य उदाहरति। सूत्रार्थः कः? सूत्रार्थः अध्यर्थपूर्वक पणशब्दः अथवा पादशब्दः अथवा माशशब्दः अथवा शतशब्दः अथवा द्विगुसमासयुक्तः पणशब्दः, पादशब्दः, माशशब्दः अथवा शतशब्दः वा तादृशात् प्रातिपदिकात् आर्हीयेषु अर्थेषु यत् इति प्रत्ययः भवति इति सूत्रस्य अर्थः। एवं खलु। ठञः ठको वा अपवादः। अध्यर्थपण्यं द्विपण्यम् इति उदाहरणं दत्तम्। एवं खलु। तर्हि अध्यर्थपण्यं द्विपण्यं व्याख्याता कथयति। अध्यर्थपणेन क्रीतम् इत्यर्थः।
अध्यर्थपणशब्दात् यति सति अलोपः भवति। अध्यर्थपण या अध्यर्थपण्यम् इति सिद्ध्यति। द्विपण्यं तत्र द्वाभ्यां पणाभ्यां क्रीतं द्विपणेन क्रीतम् इत्यपि वक्तुं शक्नुमः। यति सति द्विपण या अलोपः द्विपण्य सु अं पूर्वरूपं च विधाय द्विपण्यम् इति रूपं सिद्धं भवति। ततः द्विपाद्यम् आदौ अध्यर्थपाद्यं तर्हि अध्यर्थपादेन क्रीतं। यति सति अध्यर्थपाद य अलोपः अध्यर्थपाद् य अध्यर्थपाद्य सु अं पूर्वरूपं च विधाय अध्यर्थपाद्यम् इति सिद्ध्यति। एवं खलु द्विपादेन क्रीतं द्विपाद्यं यत् प्रत्ययः अस्ति सर्वत्रापि। अग्रे कथयति व्याख्याता द्वाभ्यां पादाभ्यां चतुर्थांशाभ्यां क्रीतम् इति विग्रहः। द्वाभ्यां पादाभ्यां चतुर्थांशाभ्याम् एवं नाम चतुर्थस्य अंशभूतौ चतुर्थस्य कस्यचित् अंशभूतः भवति खलु पादः। अतः तादृश चतुर्थस्य कस्यचित् अंशभूतौ एतौ यौ पादौ स्तः ताभ्यां क्रीतम् इति विग्रहः अत्र उच्यते। चतुर्थांशाभ्याम् इति तु अर्थस्फोरणाय विवेचनं कृतं। कथयति यति यस्य इत्यकारलोपः नाम यति परतः यस्य इति चैतन्येन अत्र अकारलोपः नाम यस्य चैतन्येन अकारस्य लोपो भवति इति भावः। द्विपाद्य इति सिद्ध्यति इत्यर्थः। अर्ध्यर्थपाद्यमित्यपि द्विपाद्यमित्यपि सिद्ध्यति इत्यर्थः यस्य चैतन्येन अकारलोपे सति इति भावः। एवं खलु अग्रे कथयति इह पादः पद इति न। एवं खलु पाद इति नाम यस्य चैतन्येन अकारस्य लोपानन्तरं पादः पद इत्यनेन सूत्रेण पाद इत्यस्य शब्दस्य स्थाने तत्र पद इति आदेशो न भवति इत्यर्थः। एवं खलु कुतः न भवति तत्र कारणम् उच्यते। यस्य इति लोपस्य स्थानिवद्भावात् इति यस्य चैतन्येन यति परतः पाद इत्यत्र दकारोत्तरवर्ती यः अकारः अस्ति सः स्थानिवद्भावं प्राप्नोति। नैव तस्य अकारस्य यः लोपादेशः विहितः सः लोपादेशः स्थानिवद्भावं प्राप्नोति। एवं खलु लोपः अवत् स्यात् केन कथयति व्याख्याता अचः परस्मिन् इत्यनेन इति भावः। परनिमित्तः अजादेशः स्यात् पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये इति खलु उच्यते। परनिमित्तः अजादेशः स्यात् पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये। तर्हि अत्र यकारनिमित्तः नाम यत् प्रत्ययनिमित्तः अजादेशः नाम लोपादेशः स्थानिवत् स्यात् नाम अवत् स्यात् पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये। पूर्वत्वेन अत्र कः विधिः दृश्यमानः वर्तते पाद इत्यस्य स्थाने पदादेशः। अतः प्रकृते पाद इत्यस्य स्थाने पादः पद इत्यनेन पदादेशः कर्तुं न शक्यते। पादः पद इति च सूत्रम् अस्माभिः प्राक्तनप्रकरणेषु पठितं भवति। एवं किल अग्रे कथयति प्राण्यङ्गार्थस्यैव तत्र ग्रहणात् उपरि कथयति पद्यत्यदर्थे इत्यपि सूत्रं पूर्वं पठितमासीत्। एवं किल तस्य सूत्रस्य अर्थः कः इति चेत् तत्र उच्यते यत् प्रत्यये परतः पाद इत्यस्य पद इति आदेशः भवति अतदर्थे इति तेनापि अत्र पदादेशः भवितुं नार्हति।
उक्तं खलु पद्यत्यदर्थे इत्यपि न कुतः प्राण्यङ्गार्थस्यैव तत्र ग्रहणात्। प्रकृते तु चतुर्थांशभूतौ पादौ गृहीतौ वर्तेते, एवं किल। प्रकृतिप्राण्यङ्गत्वेन पादशब्दः न गृहीतः वर्तते, एवं खलु। कस्यचित् पुस्तकस्य वा अथवा कस्यचित् भूभागविशेषस्य वा अथवा कस्यचिदपि तत्र वस्तुनः चत्वारः भागाः क्रियन्ते चेत् तस्य एकः भागः पादः इत्युच्यते, एवं किल। तर्हि प्रकृते तु नाम पद्यत्यदर्थे इत्यत्र तु प्राण्यङ्गार्थवाचकस्य एव अथवा प्राण्यङ्गवाचकस्य एव पादशब्दस्य पदादेशः भवति, न तु सामान्य नाम प्राणीतरवाचकस्य पादस्य अथवा प्राण्यङ्गेतरवाचकस्य अथवा प्राणीतराङ्गवाचकस्य पाद इत्यस्यापि तत्र ग्रहणं भवति, तस्य न भवति इति भावः। अतः तेन सूत्रेणापि अत्र पदादेशः यति परतः पद्यत्यदर्थ इत्यनेन कर्तुं नैव शक्यते। इदमपि सूत्रं पूर्वम् अस्माभिः पठितं वर्तते। अग्रे कथयति इह सूत्रे पणमाशसाहचर्यात् पणपादमाश एवं खलु माश अपि च शत इत्यपि शब्दद्वयमस्ति खलु, तस्य उदाहरणं तत्र मूले न दृश्यते, परन्तु तस्यापि उदाहरणं वक्तव्यं खलु। मानव अध्यर्थमाशेन क्रीतम् अध्यर्थमाश्यं द्विमाशेन क्रीतं द्विमाश्यम् अध्यर्थशतेन क्रीतम् अध्यर्थशत्यं द्विशतेन क्रीतं द्विशत्यम् इति वा वक्तव्यं, परन्तु कञ्चन विशेषम् अग्रे कथयन् अस्ति, पश्यामः। इह सूत्रे पणमाशसाहचर्यात् पादशब्दोऽपि परिमाणविशेषवाची गृह्यते। एवम् अस्य सम्बन्धः तु पूर्वमेव, नाम पद्यत्यदर्थे न प्रवर्तते प्राण्यङ्गस्यैव तत्र गृहीतत्वात् इति यदुक्तं तत्रैव अस्याः पङ्क्तेः सम्बन्धः वर्तते। नाम प्रकृते तु अस्मिन् सूत्रे पणमाश शब्दसाहचर्यात् पणशब्दः प्राण्यङ्गवाचकः नास्ति, माशशब्दोऽपि प्राण्यङ्गवाचकः नास्ति, अतः तयोः अप्राण्यङ्गवाचकयोः साहचर्यात् पादशब्दोऽपि अत्र परिमाणविशेषवाचकः एव गृह्यते, न तु प्राण्यङ्गवाचकः इति भावः। सम्यक्। वस्तुतः अन्यानि अपि उदाहरणानि सन्ति, तदेव उदाहरणद्वयं यदुक्तमेव, परन्तु तदत्र न दत्तं, यतः तत्र माशशब्दः अपि वर्तते शतशब्दः अपि वर्तते, उक्तमेव मया, परन्तु तत्र कश्चन विशेषः न स्याद् वा इति चिन्तयन् अस्मि। नास्ति, अतः तदपि उदाहरणम् अत्र अवगन्तव्यम्। अध्यर्थमाशेन क्रीतम् अध्यर्थमाश्यम् द्विमाशेन क्रीतं द्विमाश्यम् अध्यर्थशतेन क्रीतम् अध्यर्थशत्यम् द्विशतेन क्रीतं द्विशत्यम् इति इमानि अपि उदाहरणानि बोध्यानि। पश्यामः अग्रे यदि कोऽपि विशेषः स्यात् तर्हि द्रष्टव्यः, परन्तु अत्र अविशेषादेव नाम अध्येतारः एतानि उदाहरणानि अपि अवगमिष्यन्ति इति कृत्वा मूले न दत्तवान् न च अहं पश्यन्नस्मि। बहुत्र करोति खलु, सर्वाणि उदाहरणानि न कथयति, अथवा इत्यादि इति वा वदति, परन्तु उपरि इत्यादि इत्यपि न उक्तवान्। अस्तु, तथापि इमानि अपि उदाहरणानि माशशब्दमादाय शतशब्दमादायापि उदाहरणानि सम्भवन्ति इति कृत्वा मया उक्तं भवतु। एतावान् विशेषः अस्मिन् सूत्रे अत्र भवति। इदानीम् अग्रिमं सूत्रम् अस्माभिः अत्र पठ्यते। तद्धि एवं शाणाद्वा इति, तत्र शाणात् इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति, वा इति अव्ययपदं भवति,
तत्र प्रकृतसूत्रं प्रति पणपादमाशशताद्यतित्यस्मात् सूत्रात् यत् इत्यनुवर्तते यत् अध्यर्थपूर्वदिगोरुगसंज्ञायाम् इत्यस्मात् अध्यर्थपूर्वदिगोः इति अनुवर्तते आर्हादुगोपुच्छसङ्ख्यापरिमाणाठक् इत्यस्मात् सूत्रात् आर्हात् इत्यनुवर्तते तद्धिताः ज्ञाप्रातिपदिकाः प्रत्ययः परश्च समर्थानां प्रथमा द्वा एते च अधिकाराः अत्र लभ्यन्ते सूत्रार्थः मूले तु तावत् यत् स्यात् पक्षे ठञ् इत्युक्तम् व्याख्याता कथयन्नस्ति पक्षे ठञ् इति कथयति आर्हादिति ठग्विदः आर्हादु गोपुच्छसङ्ख्यापरिमाणात् ठक् इति आर्हादगोपुच्छ इति अस्तु आर्हादिति ठग्विदः परिमाणपर्युदासात् ठञ् भावः इति तत्र ठग्विदः परिमाणपरिदा नाम आर्हादगोपुच्छसङ्ख्यापरिमाणात् नाम अगोपुच्छसङ्ख्यापरिमाणात् तत्र परिमाणस्य परिदासः नाम निषेधः खलु कृतः वर्तते अतः ठक् तु भवितुं नार्हति अतः पक्षे औत्सर्गिकः ठञ् एव अत्र भविष्यति इति भावः इति मनसि कृत्य ठञ् इति उक्तवान् कस्मिन् अर्थे आर्हीये अर्थे आर्हीयेषु अर्थेषु समीचीनं कस्माच्च अध्यर्थपूर्वक शाणशब्दात् द्विगुसमासयुक्ताच्च शाणशब्दात् यत् प्रत्ययः आर्हीयेषु अर्थेषु इति सूत्रस्य अर्थः मूले किमुक्तम् आम् तस्य लुक् ठञः लुक् नाम ठञः इति भावः एवं खलु कथयति अत्र अध्यर्थपूर्वात् इति द्विगोः इति जानुवर्तते इति अभिप्रेत्य अध्यर्थपूर्वम् उदाहरति अध्यर्थशाण्यं यत् प्रत्यये पक्षे अध्यर्थशाणेन क्रीतम् इत्यस्मिन् अर्थे यत् प्रत्ययः अध्यर्थशाण यस्य इत्यनेन अलोपः अध्यर्थशाण् य अध्यर्थशाण्य सु अं पूर्वरूपं च विधाय अध्यर्थशाण्यम् इति रूपं सिद्धं भवति इति भावः अग्रे अध्यर्थशाणम् इति एवं खलु तत्र अध्यर्थशाणेन क्रीतम् इत्यस्मिन् अर्थे पक्षे ठञ् यः भवति तस्य ठञः कथयति व्याख्यातः यति ठञो लुकि च रूपं नाम यति रूपं भवति अध्यर्थशाण्यं लुकि च ठञः लुकि च रूपं भवति अध्यर्थशाणम् इति एवं किल तत्र ठञः लुक् औत्सर्गिक ठञ्यः विहितः तस्य लुककेन अध्यर्थपूर्वद्विगोर्लुकसंज्ञायाम् इत्यनेन लुक् भवति एवं खलु तेनैव खलु वक्तव्यः अस्तु अग्रे कथयति अथ शाणान्तद्विगोरुदाहरणं वक्ष्यन् विशेषमाह इति नाम शाणान्तद्विगोः उदाहरणं वक्ष्यते अग्रे एतावता तु अस्माभिः अध्यर्थपूर्वक शाणान्तस्य उदाहरणद्वयं दृष्टम् अध्यर्थशाण्यं द्वैषाणं द्विषाण्यम् इति रूपत्रयम् अग्रे इतोपि द्रष्टव्यं वर्तते शाणान्तद्विगोः उदाहरणत्रयं द्रक्ष्यते एवं खलु तर्हि कथयति उदाहरणं वक्ष्यन् नाम तदिदं तस्य उदाहरणं शाणान्तस्य उदाहरणत्रयम् अग्रे वक्ष्यते तत्र विशेषः वर्तते अतः तस्य विशेषार्थम् अग्रे सूत्रं कथयति आदौ किं द्वित्रिपूर्वादञ्च तदिदं सूत्रत्वेन दृश्यते पुस्तके परन्तु व्याख्याता तु अन्यदेव कथयन्नस्ति किं वार्तिकमिदं भवितुमर्हति कदाचित् अस्य सविधे पुस्तकानां पाठे इदं तावत् वार्तिकत्वेन पठितं स्यात् अस्य सविधे वार्तिकत्वेन अस्य पाठः स्यात् सूत्रत्वेन न स्यात् परन्तु पुस्तके तु तत्र
सूत्रत्वेन एव इदं दृश्यते। वार्तिकमिदं वर्तते इत्यस्मिन् विषये तत्त्वबोधिन्यां तु सद्यः न दृश्यते, विशेषेण दृष्ट्वा कदाचित् दृश्येत। अर्थात् बहु अस्ति तत्र विचारः। नैव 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 हा सोऽपि वार्तिकमेव कथयन्नस्ति। पश्यन्तु अधस्तात् उपरि चतुर्थी पङ्क्तिः अस्ति, द्वित्रिपूर्वादण च इति वार्तिकस्थोण तु भिद्यते इति। तर्हि वार्तिकत्वेनापि पाठः अस्य वर्तते इति ज्ञायते। अस्तु, प्रकृते अस्मत्पुरतस्तु सूत्रत्वेन पाठः लब्धः वर्तते इति कृत्वा वयं सूत्रत्वेन पठेम। तत्र सूत्रे द्वित्रिपूर्वात् इति एकं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। अणु इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। च इति अव्ययं भवति। कथं विग्रहः? द्वौ च त्रयश्च, द्वित्रयः इतरेतरयोगद्वन्द्वः। द्वित्रयश्च पूर्वे, द्वित्रयः पूर्वे यस्मिन् अथवा यस्य सः द्वित्रिपूर्वः, तस्मात् द्वित्रिपूर्वात् इत्येवम् अत्र विग्रहः उच्यते। एवम् इतरेतरयोगद्वन्द्वगर्भबहुव्रीहिसमासः अत्र वर्तते। अण इति प्रथमान्तं, च इति अव्ययम् इत्युक्तमेव। अत्र शाणाद्वा इत्यस्मात् सूत्रात् शाणात् इत्यनुवर्तते। पणपादमाशशताद्यदित्यस्मात् सूत्रात् यत् इत्यनुवर्तते। ततः आर्हादो पुच्छसङ्ख्यापरिमाणाठक् इत्यस्मात् सूत्रात् आर्हात् इत्यस्य अनुवर्तनं भवति। तथिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एते च अधिकाराः अत्र लभ्यन्ते। समीचीनं। ततः सूत्रस्य अर्थः कर्तव्यः। मूले उच्यते शाणादित्येव एवं खलु। अर्थात् शाणशब्दः यः द्विपूर्वकः त्रिपूर्वकश्च, तस्मात् तत्र अण् इति प्रत्ययोऽपि भवति। चाद्यत् नाम चकारात् तत्र यत् प्रत्ययोऽपि विधीयते। आर्ह्येषु अर्थेषु इति भावः। व्याख्याता कथयति चाद्यदिति पाक्षिको यत् चकारेण समुच्चीयते इत्यर्थः। नाम चकारेण एषः समुच्चयः क्रियते इति भावः। ततः अग्रे कथयति ततश्च यतः अभावे ठञपि लभ्यते इति। एवं खलु। नाम प्रकृते चाद्यते इत्युक्तं खलु। नाम सूत्रे एतेन सूत्रेण तु अणप्रत्ययः विधीयते। सम्यक्। चकारसामर्थ्यात् गतसूत्रेण विहितः यः यत् सः अपि स्वीक्रियते। गतसूत्रेण च यः विहितः यत् सः यत् तु वा विहितः। अतः सः यत् विकल्पसहितः एव अत्रापि अनुवर्तते। विकल्पं त्यक्त्वा तु सः अत्र नागन्तुं शक्नोति। एवं खलु। अतः सः यदपि अत्र भवति तदेव कथयन्नस्ति व्याख्याता। पाक्षिकः यत् चकारेण समुच्चीयते इति भावः इत्यर्थः। ततश्च यतः अभावेन सः यत् यस्मिन् पक्षेन भवति तस्मिन् पक्षे ठञपि लभ्यते इति। गतसूत्रे वाग्रहणसामर्थ्यात् इति भावः। यतः गतसूत्रेण विहितः ठञ् वैकल्पिकः, विहितः यत् ठञ् न विहितः यत् वैकल्पिकः। अतः एवं खलु। अतः कथयति तदाह किमाह मूले पश्यन्तु तेन त्रैरूप्यमिति। अतः त्रीणि रूपाणि अत्र भवन्ति इति भावः। एवं खलु। कथयति अणा यथा ठञा चेत्यर्थः। अण तु एतेनैव सूत्रेण क्रियते।
यकारः यत् प्रत्ययः गतसूत्रेण स्वीक्रियते स च विकल्पं विभाषां स्वीकृत्य एव प्रवर्तते। अतः तत्र पक्षे यः ठञ् विधीयते सः अपि अत्र आयाति इत्यर्थः। सम्यक्। कथयति अणि परिमाणान्तस्य इत्युत्तरपदवृद्धिम् आशङ्क्याः। एवं खलु तत्र द्विषाणेन क्रियत इत्यस्मिन् अर्थे अण विधीयते खलु। अतः तत्र परिमाणान्तस्य संज्ञाषाणयोः इत्यनेन सूत्रेण वृद्धिः स्यात्, परन्तु तेन वृद्धिर्न भवति। कथयति परिमाणान्तस्येति मूले पश्यन्तु। परिमाणान्तस्य असंज्ञाषाणयोः इति पर्युदासात् आदिवृद्धिरेव। नाम तत्र असंज्ञाषाणयोः इत्युक्तं, नाम संज्ञायां गम्यमानायां न, अपि च षाणोत्तरपदत्वं भवति तदापि, नाम षाणोत्तरपदत्वेनापि तत्र वृद्धिः न इति। अतः प्रकृते उत्तरपदवृद्धिः उत्तरपदादिवृद्धिर्न भवति, परन्तु आदिपदादिवृद्धिरेव भवति इति भावः। एवं खलु। यद्यपि उत्तरपदादिवृद्धौ अपि तत्र आ इत्येव अस्ति पूर्वमेव, तथापि उत्तरपदवृद्धिविधाने आदिवृद्धिः निवृत्ता स्यात्, अपेक्षिता तु अत्र आदिवृद्धिरेव। अतः अषाणयोः इति प्रतिषेधस्तत्र उक्तः इति भावः। अतः द्विषाण अण द्वैषाण अद्वैषाण अद्वैषाण सु अं पूर्वरूपं च विधाय द्वैषाणम् इति सिद्ध्यति इत्यर्थः। सम्यक्। ततश्च यतः पक्षे द्विषाण्यं तत्र तु वृद्धेः निमित्तम् एव नास्ति परतः इति कृत्वा वृद्धिर्न भवति। अतः द्विषाणेन क्रीतं द्विषाण्यम् इत्येव रूपं भवति। एवं खलु। पक्षे ठञ् अपि भवति, परन्तु तस्य ठञः लुक् भवति अध्यर्थपूर्वसंज्ञायां प्रायः तेन। अतः लुकः पक्षे द्विषाणं तद्वद् तथैव तिष्ठति। ठञः लुकः पक्षे द्विषाणम् इति तृतीयं च रूपं तत्र लभ्यते इति भावः। सम्यक्। एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रे कथयति ठयादयस्त्रयोदशेति मूले पश्यन्तु। इह ठयादयस्त्रयोदशप्रत्ययाः प्रकृताः। ते ठयादयः त्रयोदश के? ठञ् इत्यतः आरभ्य एतावत्पर्यन्तं ठयादयः त्रयोदशप्रत्ययाः ते के इति चेत् तान् व्याख्याता स्मारयन्नस्ति। तत् पश्यन्तु। प्राग्वतेष्ठञ् इत्यनेन ठञ् खलु विहिते इति ठञ्। आर्हात् इति ठक् अर्थात् आर्हादगोपुच्छसङ्ख्या, आर्हादगोपुच्छसङ्ख्या परिमाणा ठक्। अग्रे शताच्च इति ठन्यतौ। एवं खलु। ठञ् ठक् ठन्यतौ चत्वारः जाताः। शताच्च ठन्यता वशते इत्यनेन इत्यर्थः। अग्रे संज्ञया इति कन्। संज्ञया इत्यनेन कन् भवति वा, अथवा संख्याया अतिशदन्तायाः कन् इत्यनेन कन् भवति खलु। अतः संज्ञया इति कथमुच्यते, किं तत् सूत्रम्, एतत् चिन्तनीयम्। अस्तु। कन् कति जातः? पञ्च जातः खलु। अग्रे विंशतिभ्यां डुन्नसंज्ञायाम् इति डुन्। सम्यक्। कंसाट्टिठन् इति टिठन् कति जाताः? 7 खलु। ततः शूर्पादयन्यदरस्याम् इति अञ् 8। एवं खलु। शतमान इत्यण, शतमानविंशतिकसहस्रवसनादरण इत्यनेन अण 9। विंशतिकात् खः 10, खार्या ईकन् 11, पणपादमाशदाद्यत इति यत् 12, द्वित्रिपूर्वादण च इति वार्तिकोक्त अण 13 इत्येवं 13 इत्यर्थः। मूलेपि 13 इत्येव उक्ताः खलु। अस्याः अवशिष्टायाः पङ्क्तेः समन्वयनम् अग्रिमे पाठे करिष्यते। अधुना तावत्
अद्यतनपाठे तावत् एतावानेव विशेषः अत्र पठ्यते। पङ्क्तिमनुसृत्य वयम् अग्रिमं प्रपञ्चनं प्रति अग्रिमे प्रपञ्चे प्रवेक्षयामः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। एवञ्च तद्धितेषु ठञधिकारे तत्र आर्हीयप्रकरणस्यास्य अस्माकं क्रमे षष्ठः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।